अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोर ऋषिः अनुष्टुप् छन्दः श्रीसङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषस्य एष रुद्रो देवता। नमः शिवायेति बीजम्, शिवतरायेति शक्तिः, महादेवायेति कीलकम्। श्रीसाम्बसदाशिवप्रसादसिद्ध्यर्थे जपे विनियोगः। अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः। दर्शपूर्णमासात्मने तर्जनीभ्यां नमः। चातुर्मास्यात्मने मध्यमाभ्यां नमः। निरूढपशुबन्धात्मने अनामिकाभ्यां नमः। ज्योतिष्टोमात्मने कनिष्ठिकाभ्यां नमः। सर्वक्रत्वात्मने करतलकरपृष्ठाभ्यां नमः। अग्निहोत्रात्मने हृदयाय नमः। दर्शपूर्णमासात्मने शिरसे स्वाहा। चातुर्मास्यात्मने शिखायै वषट्। निरूढपशुबन्धात्मने कवचाय हुम्। ज्योतिष्टोमात्मने नेत्रत्रयाय वौषट्। सर्वक्रत्वात्मने अस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। आपादारणभस्तलान्तभुवनब्रह्माण्डमाविस्फुरज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतमेकमीशमनिशं रुद्रानुवाकाञ्च बन्ध्याये दीप्सितसिद्धके ध्रुवपदं विप्रोऽभिषिञ्चेच्छिवम्। ब्रह्माण्डव्याप्तदेहाभजितहिमरुचाभासपाराभुजङ्गैः कण्ठे कालाः कपर्ताकलितशशिकलाश्चण्डकोदण्डहस्ताः त्र्यक्षा रुद्राक्षमालाः प्रकटितविभवाः शाम्भवा मूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभवानप्रयञ्चन्तु सौख्यम्। शञ्च मे मगश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनशश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे कशश्च मे भगश्च मे द्रविणञ्च मे गन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे लगश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामगच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे न मित्रञ्च मे भगञ्च मे सुगञ्च मे शकटञ्च मे सूषा च मे सुदिनञ्च मे। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमो भगवते रुद्राय। नमस्ते रुद्रमन्यव उतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। यातिगिषुः शिवतमा शिवं बभूवते धनुः। शिवाशरव्यायातवतया नो रुद्रमृडगा। याते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः। यामिषं गिरिशन्तहस्ते बिभर्ष्यस्तवे। शिवाङ्गिरित्रतां कुरु पाहि पुंसीः पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाच्छावदामसि। यथा नः सर्वमिज्जगदयक्ष्मकुं सुमना असत्। अध्यवोचतधिभक्ता प्रथमो दैव्योऽभिषक्। अहीगिश्च सर्वान् जम्भयन् सर्वाश्च गातु धान्यः। असौ यस्ताम्रो अरुण उत बभ्रस्तु मङ्गलः। ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेड ईमहे। असौ यो वसर्पति नीलग्रीवो विलोहितः। उतैनं गोपा अदृशन्नदृशन्नुदहार्यः। उतैनं विश्वाभूतानि सदृष्टो मृडगातिनः। नमो अस्तु नीलग्रीवागसहस्राक्षागमीढुषे। अथो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः। प्रमुञ्चधन्वनस्त्वमुभगोरात्निगोर्जाम्। याश्च ते हस्त इषवः पराता भगवो वपा। अवतत्यधनुस्त्वगुं सहस्राक्षशते शुधे। निशीर्यशल्यानां मुखा शिवो नः सुपना भव। विज्यन्धनुः कपर्दिनो विशल्यो बाणवागुम् उत। अनेशन्नस्येषव आभुरस्य निषङ्गतिः। या ते हेतृम्मीढुष्टमहस्ते बभूव ते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मगा परिभुजा। नमस्ते अस्त्वायुधागादातताकधृष्णवे। उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो य इषुधिस्तवारे अस्मन्निधेहितम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जरागद्विषीमते पथीनां पतये नमो नमो बभ्रुषाकविव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपभीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तताविने क्षेत्राणां पतये नमो नमः सूतायाहन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वानजाय कक्षाणां पतये नमो नमो भुवन्तके वारिवस्कृतायौषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीतागधावते सत्त्वनां पतये नमः। नमः सहमानागनिव्याधिन आव्याधिनीनां पतये नमो नमः कुकुभागनिषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिन इषुधिपते तस्कटानां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो रुचेरवे परिचरागारण्यानां पतये नमो नमः सृकाविभ्यो जघागुं सद्भ्योमुष्णतां पतये नमो नमो शिवद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नम उष्णीशिने गिरिचराय कुलुञ्चानां पतये नमो नम इषुपद्भ्यो धन्वाविभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आगच्छद्भ्यः विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यश्च गानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यस्तभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः। नम आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नमो उगडाभ्यस्त्रगुंहतीभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टे एभ्यो निषादेभ्यश्च वो नमो नम इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुग्भ्यश्वरिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः। नमो भवाग च रुद्राग च नमः शर्वाग च पशुपतगे च नमो नीलग्रीवाग च शितिकण्ठाग च नमः कपर्दिने च व्युप्तकेशाग च नमः सहस्राक्षाग च शतधन्वने च नमो गिरिशाग च शिपिविष्टाग च नमो मीढुष्टमाग चेषुपते च नमो ह्रस्वाग च वामनाग च नमो बृहते च वर्षीकसे च नमो वृद्धाग च संवृध्वने च नमो अग्र्याग च प्रथमाग च नमः आशवे चाजिराग च नमः शीघ्र्याग च शीभ्याग च नम ऊर्म्याग च वस्वन्याग च नमः स्रोतस्याग च द्वीप्याग च नमो ज्येष्ठाग च कनिष्ठाग च नमः पूर्वजाग चापरजाग च नमो मध्यमाग चापगल्भाग च नमो जघन्याग च बुद्ध्रियाग च नमः सोऽभ्याग च प्रतिसर्याग च नमो याम्याग च क्षेम्याग च नम उर्वर्याग च खल्याग च नमः श्लोक्याग चावसान्याग च नमो वन्याग च कक्ष्याग च नमः श्रवाग च प्रतिश्रवाग च नम आशुषेनाग चाशुरथाग च। नमः शूराय चावभिन्दते च नमो वर्मिणे च वधूथिने च नमो बिल्बिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहरण्याय च नमो धृष्णवे च प्रभृशाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषुधिमते च नमस्तीक्ष्णेशवे चागुधिने च नमस्वागुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्दाय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईधृगाय च तप्याय च नमो वात्याय च रेष्मिकाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतके च नम उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीगसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नम आतार्याय च लाद्याय च नमः शष्प्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नम इरिण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षगणाय च नमः कपर्दिने च पुलस्तके च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो ओः कृतङ्ग्याय च निवेश्याय च नमः पागुंसव्याय च रथस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नम ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णषद्याय च नमोपगुरमानाय चाभिघ्नते च नम आक्षितते च प्रक्षितते च नमो भक्तिरिकेभ्यो देवानागुं हृदकेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः। द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्माधोमो एषां किञ्चनाममत्। या ते रुद्रशिवा ततोः शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजीतगानो मृडजीवसे इमागुं रुद्राय तपसे कपर्दिने क्षगद्वीरागप्रभरामहे मतिम्। यथा नः शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम्। मृडानो रुद्रोतनामयस्कृधि क्षगद्वीरागनमसा विधेमते। यच्छञ्च गोश्च मनुरागचे पिता ततश्याम तव रुद्रप्रणीतौ। मानो महान्तमुतमानो अध्वकं मान उक्षन्तमुतमान उक्षितम्। मानोऽवधीः पितरं मोदमातरं प्रियामानस्तनुवो रुद्ररीरुषः। मानस्तोकेतनगे मान आगुशिपानो गोषुपानो अश्वेषुरीरुषः। वीरान्मानो रुद्रभावितोपधीर्हविष्मन्तो नमसा विधेमते। आरात्ते गोघ्न उत पूरुषग्ने क्षगद्वीरागसुम्नभस्मे ते अस्तु। रक्षा च नो अधिशतेव ब्रूह्यथा च नः शर्म गच्छद्विबर्हाः। स्तुहि श्रुतं गर्तसतिं युवानं मृगन्न भीममुपहत्रमुग्रम्। मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः। परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषश्चतुर्मतिरघायोः। अवस्थिरामघवद्भ्यस्तनुष्वमीध्वस्तोकागतनयागमृडग। मीढुष्टपशिवतमशिवो नः सुपना भव। परमे वृक्ष आकुधन्निधाय कृत्यं वसान आचरपिनाकं बिभ्रताकही। विकिरितविलोहित नमस्ते अस्तु भगवः। यास्ते सहस्रकुंहेतगौण्यमस्मन्निवपन्तु ताः। सहस्राणि सहस्रधा बाहुवोस्तव हेतयः। तासामीशानो भगवः पराचीना मुखाकृधि। सहस्राणि सहस्रशोके रुद्रा अधिभूम्याम्। तेषाकुं सहस्रगोजने वधन्वानि तन्वसि। अस्मिन्महत्यर्णवेऽन्तरिक्षे भवा अधि। नीलग्रीवाश्चितिकण्ठाः शर्वा अधः क्षपाचराः। नीलग्रीवाश्चितिकण्ठादिवगुं रुद्रा उपश्रिताः। ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः। ये भूतानामधिपतको विशिखासः कपर्दिनः। ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनान्। ये पथां पथि रक्षक ऐलभृतायव्युधः। ये तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिणः। य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे। तेषागुं सहस्रगोजने वधन्वानि तन्मसि। नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि। येषामन्नं वातो वर्षमिषभस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते गन्विश्वागश्च नो द्वेष्टितं वोजम्भे दधामि। त्र्यम्बकं गजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयवामृतात्। यो रुद्रो अग्नौ यो अप्सुग ओषधीषुको रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु। तमुष्टिः यः सुषुः सुधन्वाजो विश्वस्य क्षिगतिभेषजस्य यक्ष्वामहेशौ उपनसाकरुद्रन्नमोभिर्देवमसुरन्दुवस्य। अयं मे हस्तो भगवानयं मे भगवत्तरः। अयं मे विश्वभेषजोजकं शिवाभिमर्शनः। एते सहस्रमयुतं पाशा मृत्योमर्त्याय हन्तवे। तानि यज्ञस्य मायया सर्वानवगजामहे। मृत्यवे स्वाहा मृत्यवे स्वाहा। ॐ नमो भगवते रुद्रागविष्णवे मृत्युर्मे पाहि। प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः। तेनान्नेनाप्यायस्व। नमो रुद्रागविष्णवे मृत्युर्मे पाहि। सदाशिवोम्।